रुचिरा द्वितीयो भागः सप्तम वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः। द्वितीयः पाठः दुर्बुद्धिः विनश्यति। अस्ति मगध देशे फुल्लोत्पल नाम सरः, तत्र संकट विकटौ हंसौ निवसतः। कम्बुग्रीव नामकः तयोः मित्रम् एकः कूर्मः अपि तत्रैव प्रतिवसति स्म। अथ एकदा धीवराः तत्र आगच्छन्, ते अकथयन्, वयं श्वः मत्स्यकूर्मादीन् मारयिष्यामः। एतत् श्रुत्वा कूर्मः अवदत्, मित्रे किं युवाभ्यां धीवराणां वार्ता श्रुता? अधुना किम् अहं करोमि? हंसौ अवदताम्, प्रातः यद् उचितं तत् कर्तव्यम्। कूर्मः अवदत्, नैवं, तद् यथाहम् अन्यं ह्रदं गच्छामि तथा कुरुतम्। हंसौ अवदताम्, आवां किं करवाव? कूर्मः अवदत्, अहं युवाभ्यां सह आकाशमार्गेण अन्यत्र गन्तुम् इच्छामि। हंसौ अवदताम्, अत्र कः उपायः? कच्छपः वदति, युवां काष्ठदण्डम् एकं चञ्च्वा धार्यताम्, अहं काष्ठदण्डमध्ये अवलम्ब्य युवयोः पक्षबलेन सुखेन गमिष्यामि। हंसौ अकथयताम्, संभवति एषः उपायः, किन्तु अत्र एकः अपायोऽपि वर्तते। आवाभ्यां नियमानं त्वामवलोक्य जनाः किञ्चित् वदिष्यन्ति एव। यदि त्वमुत्तरं दास्यसि तदा तव मरणं निश्चितम्, अतः त्वम् अत्रैव वस। तत् श्रुत्वा क्रुद्धः कूर्मः अवदत्, किमहं मूर्खः? उत्तरं न दास्यामि, किञ्चिदपि न वदिष्यामि। अतः अहं यथा वदामि तथा युवां कुरुतम्। एवं काष्ठदण्डे लम्बमानं कूर्मं पौराः अपश्यन्, पश्चाद् अधावन् अवदन् च, हंहो महदाश्चर्यं, हंसाभ्यां सह कूर्मोऽपि उड्डीयते। कश्चित् वदति, यद्ययं कूर्मः कथमपि निपतति तदा अत्रैव पक्त्वा खादिष्यामि। अपरः अवदत्, सरस्तीरे दग्ध्वा खादिष्यामि। अन्यः अकथयत्, गृहं नीत्वा भक्षयिष्यामि इति। तेषां तद्वचनं श्रुत्वा कूर्मः क्रुद्धः जातः, मित्राभ्यां दत्तं वचनं विस्मृत्य सः अवदत्, यूयं भस्म खादत। तत्क्षणमेव कूर्मः दण्डात् भूमौ पतितः, पौरे सः मारितः। अत एवोक्तम्, सुहृदां हितकामानां वाक्यं यो नाभिनन्दति, स्वकूर्म एव दुर्बुद्धिः, काष्ठाद्धस्तो विनश्यति। सुहृदां हितकामानां वाक्यं यो नाभिनन्दति, स्वकूर्म इव दुर्बुद्धिः, काष्ठाद्धस्तो विनश्यति। शब्दार्थः, सरः तालाब, कूर्मः कच्छपः कछुआ, प्रतिवसति स्म रहता था, धीवराः मछुआरे, मत्स्य कूर्मादीन मछली कछुआ आदि को
मारयिष्यामः मारेंगे, मैवम ऐसा नहीं, ह्रम तालाब को, धार्यताम धारण करें, पक्ष बलेन पंखों के बल से, औपायः हानि ही, नियमानम ले जाते हुए, अवलोक्य देखकर, लंबमानम लटकते हुए, उड्डीयते उड़ रहा है, विस्मृत्य भूलकर, भस्म राख, सुहृदाम मित्रों का, हित कामानाम कल्याण की इच्छा रखने वाले का, अभिनंदति प्रसन्नता पूर्वक स्वीकार करता है, दुर्बुद्धि ही दुष्ट बुद्धि वाला। अभ्यासः उच्चारणं कुरुतो फुल्लोत्पलम् अवलंब्य पक्त्वा कंबुग्रीवः आवाभ्याम् भक्षयिष्यामि उक्तवान् हृदम् सुहृदाम् भवद्भ्याम् उड्डीयते भ्रष्टः।